सम्प्रति एतस्य एव केन्द्रस्य मदन मोहन मालवीय मिशन इत्यपि आसीत्। सम्प्रति 2023 सेप्टेम्बर् मासात् आरभ्य मदन मोहन मालवीय PMMTT इति आसीत्। तस्य केन्द्रस्य सम्प्रति मालवीय मिशन टीचर ट्रेनिंग सेंटर इति नूतनतया आरब्धं केन्द्रमिदम्। एतस्मिन् केन्द्रे टीचर्स निमित्तम् इन सर्विस टीचर्स निमित्तं ट्रेनिंग प्रदीयते। FDP FIP ओरिएंटेशन इत्यादिकम् अग्रे अस्माकं डायरेक्टर महोदयाः एतस्य विषये विवरणं यच्छन्त्येव। एवं सामान्य परिचयः। सम्प्रति अहम् आचार्यान् मुरलीधर राव महोदयान् सम्प्रार्थयामि यत् ते कृपया केन्द्रस्य अस्य विस्तृतं परिचयं कुर्वन्तु इति। धन्यवादः। श्री गुरुभ्यो नमः। मूकोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तः राघवेन्द्रं तमाश्रयेत्। केन्द्र सर्वकारः NEP 2020 इति यदा आरम्भः सर्वकारेण कृतः तदानीम् आरभ्य NEP 2020 विषये समग्र भारते अस्मिन् विषये प्रचारः प्रसारश्च जातः। न केवलं तस्य NEP विषये प्रचारः पर्याप्तः भवति, अपि तु NEP माध्यमेन तत्र विविधकार्यक्रमाः अपि आयोजिताः। तत्र NEP मध्ये स्पष्टतया उक्तमस्ति, प्रधानतया अस्मिन् विषये फोकस् करणीयम् इति अस्ति, यत्र उत्तम अध्यापकानां निर्माणम् अत्र भवेत्। उत्तम अध्यापकाः भवन्ति चेदेव शिक्षायाः विकासः भवति। उत्तम सामाजिक निर्माणं तदा उत्तम समाजः निर्माणं तथा भवितुमर्हति इति केन्द्रसर्वकारेण चिन्तितं। तदनुगुणम् उत्तम अध्यापकानां निर्माणं कथम् इति विचिन्त्य यत्र MMTTC इति संस्थाः उद्घाटिताः। तत्र न केवलं तत्र अध्यापकानाम् उत्तम अध्यापकानां निर्माणम्, अपि तु सर्वेषु स्तरेषु प्राथमिकस्तरादारभ्य विश्वविद्यालयशिक्षापर्यन्तं ये अध्यापकाः सन्ति तेषां सर्वेषामपि उत्तम ज्ञान विद्यमान अध्यापकाः भवेयुः इति तेषां चिन्तनमस्ति। यस्मिन् देशे ज्ञानं भवति स च देशः विकसितदेशः भवितुम् अर्हति इति। अतः ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते अर्जुन न हि ज्ञानेन सदृशं पवित्रमिह विद्यते इति उक्तरीत्या ज्ञानस्य विकासः तदानीमेव भवति यदा उत्तमशिक्षकाः समाजे भवन्ति। अतः तेषां निर्माणम् आदौ कर्तव्यमिति तेषां चिन्तनमस्ति। तदर्थं UGC द्वारा HRDC ह्यूमन् रिसर्च डेवलपमेंट सेंटर द्वारा एवं PMMMNMTTC पंडित मदन मोहन मालवीय नेशन मिशन टीचर ट्रेनिंग सेंटर एतद्द्वारा बहूनि कार्याणि आयोजितानि। उत्तम अध्यापकानां निर्माणार्थं बहूनि कार्याणि आयोजितानि। अथापि इतोपि अन्यान् अंशान् अपि योजयित्वा एतादृश विषयसम्बद्ध अध्यापकाः अपि लोके भवेयुः, समाजे भवेयुः। तेन उत्तमशिक्षिताः अध्यापकाः भवन्ति इति मत्वा तत्र इदं केन्द्रम् अत्र उद्घाटितमस्ति। तत्र एतानि केन्द्राणि अस्माकं भारते 111 केन्द्राणि स्थापितानि सन्ति। MMTTC केन्द्राणि 111 केन्द्राणि स्थापितानि सन्ति। तेषु अस्माकं विद्यालये विद्यमानं केन्द्रम् अन्यतमं केन्द्रम् अस्ति। परन्तु संस्कृतजगति संस्कृतविश्वविद्यालयेषु अस्माकं विश्वविद्यालये कृते एतत् केन्द्रं दत्तमस्ति। तत्र कारणीभूताः भवन्ति अस्माकं कुलपतिमहोदयाः। तेषां प्रयत्नेन अयम् अत्र केन्द्रं प्राप्तमस्ति। अस्मिन् केन्द्रे बहूनि कार्याणि प्रचलन्ति। इतः परं
प्रत्येकस्मिन् वर्षे 24 कार्याणि आयोजनीयानि इति तैः सूचितानि सन्ति। अध्यापकानां कृते, छात्राणां कृते, रिसर्च स्कॉलर्स कृते, असिस्टेंट प्रोफेसर्स, एसोसिएट प्रोफेसर, प्रोफेसर्स एतेषां सर्वेषां कृते कार्याणि आयोजनीयानि इति तैः उक्तानि सन्ति। तत्र पूर्वम् एतदर्थं ओरिएंटेशन प्रोग्राम निमित्तम् अथवा आरसी निमित्तम् अस्माकम् अध्यापकाः अन्यत्र गत्वा कुर्वन्ति स्म। इतः परम् अस्माकं विद्यापीठे एव एतत् सर्वं वयं कर्तुं शक्नुमः। तादृशी व्यवस्था अत्र अस्ति। इतोपि तत्र इमानि मूल्यानि तत्र भवन्ति चेत् एतेषाम् अध्यापकानां कृते इमानि मूल्यानि अपि तत्र भवेयुः इति तत्र अनया संस्थया चिन्तनं कृतमस्ति। भारतीयमूल्यानि यानि सन्ति तानि मूल्यानि अपि अध्यापकानां कृते भवेयुः। लोकाचारस्य शिक्षणं तदपि अध्यापकानां कृते भवेत्। अनुसन्धानं कथं करणीयमिति, एवं प्रकाशनम्, एवं संस्थागतविकासः, एतादृश एकीकृत्य उच्चशिक्षायाः परिवर्तनमेव करणीयमिति अनया संस्थया सर्वेषु अध्यापकेषु तस्य सम्पूर्णपरिवर्तनं भवेत् इति तत्र सर्वकारेण चिन्तनं कृतमस्ति। तदर्थं 16 दिनाङ्के 2023 सेप्टेम्बर् मासे इयं संस्था उद्घाटिता अस्ति केन्द्रसर्वकारपक्षतः। अत्र अस्मिन् तत्र अनया संस्थया चिन्तनं कृतमस्ति 2026 अभ्यन्तरे देशे विद्यमान 15 लक्ष अध्यापकानां कृते तस्य एतादृशानि मूल्यानि तेषां कृते बोधयेयुः इति केन्द्रसर्वकारेण चिन्तनं कृतमस्ति। तत्र सर्वेपि प्रशिक्षणेन देशे परिवर्तनम्, एतादृशपरिवर्तनं वाञ्छति इयं संस्था। विभिन्नकौशलेषु तस्य शैली, तस्य कौशलं जनानां कृते भवेत्, तदर्थं शिक्षणं भवेत् इति। एवं GER ग्रास् एन्रोल्मेण्ट् रेशन् इति एतावत् पर्यन्तं हयर् एजुकेशन् मध्ये तेषां नामाङ्कनम् अत्यल्पमस्ति। इतः परं 50% तत्र भवेदिति केन्द्रसर्वकारेण चिन्तनं कृतं। 2017-18 तमे वर्षे 24.6% एव हयर् एजुकेशन् मध्ये नामाङ्कनं कृतं विद्यते। 2021 मध्ये 27.3% जनाः एव हयर् एजुकेशन् मध्ये नामाङ्कनं कृतं विद्यते। 21-22 वर्षे 28.4% जनाः एव नामाङ्कनं कृतमस्ति। परन्तु केन्द्रसर्वकारेण चिन्तनं कृतमस्ति इतः परं 50% जनाः, 50% जनाः नामाङ्कनं कुर्युः इति। सकलनामाङ्कन अनुपातः ततः भवेत् इति केन्द्रसर्वकारेण। एतत् शिक्षणानन्तरं सर्वेपि उन्नतशिक्षायाः कृते नामाङ्कनं कुर्युः इति तस्य चिन्तनमस्ति। एवं लिङ्गनिर्धारित एवं सामाजिक असमानतायाः न्यूनीकरणं तदपि अस्य शिक्षणस्य मुख्य उद्देश्यमस्ति। प्रपञ्चे उत्तमशिक्षकेषु चतुर्षु शिक्षकेषु एकः अस्माकं भारतीयः भवेत् इति सर्वकारस्य चिन्तनं। प्रपञ्चे ये उत्तमशिक्षकाः ये सन्ति तेषु चतुर्षु अस्माकं भारतीयः एकः भवेत् इति। एवं अनुसन्धान उत्पादने 5 देशेषु अस्माकं देशः, 5 देशेषु अस्माकं देशः एकः भवेत् इति तद् चिन्तनं कृतमस्ति। अतः शिक्षणेन सर्वेपि जनाः तथा प्रेरिताः भवेयुः इति तस्य आशयः। एवं शिक्षणस्य मुख्यम् उद्देशानि एवं भवन्ति। गुणवत्तापूर्णशिक्षणं भवेत्, गुणवत्ताशिक्षणं भवेत् इति। समानताशिक्षणं भवेत् इति। आन्लैन् शिक्षणमाध्यमेन तस्य प्राविधिक उपयोगः, टेक्नालजि तस्य उपयोगः कथं करणीयः इत्यस्मिन् विषये सर्वेषां कृते ज्ञानं भवेत् इति उद्देशं भवति। भारतीयभाषाणां विकासः, इदानीं पाश्चात्य संस्कृत आङ्ग्लभाषा कारणेन भारतीयभाषासु ह्रासः सञ्जातः, तथा न भवेत्। यदा भारतीयभाषाणां विकासः भवति तदानीमेव देशस्य विकासः भवति इति तस्य। अतः तत्रापि अयम् अंशः अपि अत्र योजितः। भारतीयभाषाणां विकासोपि भवेत् इति चिन्तनं कृतमस्ति। व्यावसायिकशिक्षा एवं बहुविषयकशिक्षणं भवेत्। सर्वेपि
छात्राः यदि अध्ययनात् परं यदि बहिरागच्छन्ति स्वयमेव जीवनं यापयितुं सामर्थ्यं तेषां भवेत्। सर्वदा सर्वेपि एवं चिन्तयन्ति सर्वकारीय उद्योगः भवेदिति। सर्वकारीय उद्योगः केषां कति जनानां कृते यच्छन्ति। अतः अत्र चिन्तनं कृतमस्ति सर्वेपि जनाः स्वकीय कौशलेन स्वयमेव जीवनं जीविकां सम्पादयेयुः, सुखेन जीवनं कुर्युः इति तथा चिन्तनं कृतमस्ति। एतद् एवं रीत्या बहवः विषयाः तत्र चर्चिताः। इदानीं तान् विषयान् कथयामश्चेत् तत्र समयः न पर्याप्तः, अतः तत्रैव अहं विरमामि। इत्थं तत्र कार्यक्रमविषये अहं किञ्चित् वक्तुम् इच्छामि। अत्र कार्यक्रमः आन्लैन् माध्यमेन कार्यक्रमः आयोजितः विद्यते। अत्र आन्लैन् मध्ये 70% अटेण्डेन्स् भवति चेत् तेषां कृते एव प्रमाणपत्रं दीयते। तत्र केवलं नामाङ्कनं कृतमस्ति इत्युक्ते तत्र प्रमाणं न दीयते। कारणम् आन्लैन् माध्यमेन अस्ति इति कृत्वा सर्वं रिकार्डिङ्ग् तत्र हेड् आफीस् यत्र अस्ति तत्रैव गच्छति। ते अस्माकं कृते अनुमतिं यच्छन्ति, वयम् एतेषां कृते प्रमाणपत्रं यच्छतु इति ते कथयन्ति, तदनुगुणं वयं प्रमाणपत्रं दद्मः। अतः सर्वेषां भागग्रहणम् अनिवार्यमेव अस्ति। तत्र अहं नामाङ्कनं कृतवान्, मम कृते प्रमाणपत्रं नास्ति इत्युक्ते तत्र न भवति, नागच्छन्ति चेत् न भवत्येव। एवं तत्र भवतां सर्वेषां कृते एकैकं मेल् ID दत्तमस्ति, मेल् दत्तमस्ति। भवन्तः एव मेल् द्वारा उद्घाटितं कृतमस्ति। यदि मेल् द्वारा उद्घाटनं कुर्वन्ति तत्र फीड्ब्याक् इति एकं फार्म् अस्ति। तत् एकं सेशन् यदा समाप्तिर्भवति झटिति तत्र प्रश्नचतुष्टयं तत्र सन्ति। अयम् अध्यापकः कथं पाठितवान्, तस्य मेटीरियल् कथमस्ति, तस्य उपयुक्तः विषयाः तत्र सन्ति वा न वा इति एवं प्रकारेण भिन्नभिन्नप्रकारेण तत्र विषयाः सन्ति। अतः भवन्तः तत्र टिक् करोति चेत् लेखनस्य अपेक्षा नास्ति, तत्र टिक् करोति चेत् पर्याप्तं, तादृशविषयः अस्ति। एवं तत्र इण्टर्नेट् मम सविधे नास्ति, अतः अहं किं करोमि इत्युक्ते वयं किमपि कर्तुं न शक्नुमः, तत् सर्वं स्वयमेव सोढव्यम् अस्ति। एवं तत्र एकैकस्मात् अन्ते एकैकस्मात् विषयात् 5 प्रश्नान् वयं स्वीकुर्मः। इदानीम् एकः अध्यापकः पाठं पाठयति, तेभ्यः वयं 5 प्रश्नान् वयं स्वीकुर्मः। अन्ते सर्वेषां कृते प्रश्नपत्रं वयं दद्मः। आन्लैन् माध्यमेन भवन्तः टिक् कुर्वन्ति, ये उत्तीर्णाः भवन्ति तेषां कृते एव प्रमाणपत्रं भवति, तदपि तत्र गच्छति। तत्सर्वम् इदानीं ट्रान्स्परेण्ट् रूपेण तत्र कृतमस्ति। तेषाम् अस्माकं हस्ते किमपि नास्ति, सर्वं तेषां हस्ते स्थापितमस्ति। केवलं रिसोर्स् पर्सन्स् तत्र किं चालनम् इत्येव अस्माकं हस्ते तत्र तैः दत्तमस्ति। तत्र एतावत्पर्यन्तम् अस्माभिः एवं चिन्तितं 100 छात्राः भवन्ति चेत् पर्याप्तमिति, परन्तु एतावत्पर्यन्तं 194 छात्राः तत्र किं योजितवन्तः। वयमपि भागग्रहणं विभिन्नेभ्यः प्रान्तेभ्यः कोणे कोणे विभिन्नेभ्यः विश्वविद्यालयेभ्यः सर्वेषां भागग्रहणम् अभवत्। इदानीं केषाञ्चन पार्टिसिपेट् कृतवन्तः, परन्तु नेट् नास्ति, नागतवन्तः, तर्हि अस्माकं कृते प्रमाणपत्रं नास्ति खलु इति चिन्ता मास्तु। प्रतिमासम् अयं कार्यक्रमः भवति। NEP कार्यक्रमः प्रतिमासं भवति। अस्मिन् मासे न भवति चेत् आगामि मासे पुनः कुर्वन्तु, तदानीं भवन्तः प्रमाणपत्रं प्राप्तुं शक्नुवन्ति। अस्मिन् पर्याये वयं एवं चिन्तितवन्तः, रिसोर्स् पर्सन्स् सर्वेपि अहं दृष्टवान्, यदा विभिन्नेषु कार्यक्रमेषु अहं दृष्टवान्, अत्र कार्यक्रमे विभिन्नेभ्यः प्रान्तेभ्यः आगत्य रिसोर्स् पर्सन्स् आगत्य आङ्ग्लभाषायां उपन्यासं यच्छन्ति। अस्माकं पाठशालाभ्यः अध्ययनं कृत्वा आगताः केचन छात्राः क्वचित् नावगच्छन्ति, क्वचित् अवगच्छन्ति, क्वचित् नावगच्छन्ति। केचन अवगच्छन्ति, प्रश्नं प्रष्टुं ततः सामर्थ्यं न भवति इति एतादृशप्रकारः भवति। अतः मया एवं चिन्तितम्, अस्माकं विश्वविद्यालये ये रिसोर्स् पर्सन्स् सन्ति अथवा अन्येषु विश्वविद्यालयेषु ये सन्ति तान् आहूय संस्कृतमाध्यमेनैव तत्र पाठनं भवति। अतः भवन्तः निर्भयेन प्रश्नान् प्रष्टुं शक्नुवन्ति।
इदानीं रिसर्च स्कालर्स् सन्ति इदानीं भवति के रिसर्च एंड डेवलपमेंट इति एकः अंशः अस्ति तत्र भवन्तः प्रष्टुं शक्नुवन्ति वयं कीदृशान् विषयान् स्वीकर्तुं शक्नुमः अनुसन्धानं कर्तुम् एतादृश भिन्न प्रश्नान् अपि स्वयं तत्र प्रष्टुं शक्नुवन्ति संस्कृतज्ञाः एव सन्ति इति कृत्वा निर्भयेन प्रश्नं प्रष्टुं शक्नुवन्ति सर्वेपि संस्कृतमाध्यमेनैव रिसर्च पर्सन् पाठं पाठयन्ति तेषां मेटीरियल् भवति मेटीरियल् सर्वम् अप्लोड् कृतमस्ति भवन्तः अपि द्रष्टुं शक्नुवन्ति अप्लोड् तेषां मेटीरियल् अपि अप्लोड् कृतमस्ति तद्दृष्ट्वा तदनुगुणं भवन्तः पठित्वा परीक्षां लेखितुं शक्नुवन्ति तादृशव्यवस्था अपि तत्र कल्पिता अस्ति इतोपि बहवः तत्र संस्थाविषये कथनीयम् इत्युक्ते बहवः विषयाः सन्ति अत्रैव विरम्य अग्रे कार्यक्रमं चालयामः धन्यवादः महोदय अत्र यथा महोदय उक्तं 194 रिजिस्ट्रेशन्स् अस्माभिः प्राप्तमिति सा संख्या अस्माभिः दिनद्वये प्राप्ता इति एकः विषयः अयं च विषयः इतोपि एकः अत्र वक्तव्यः विषयः भवति यत् आभारते विद्यमान 11 विश्वविद्यालयेषु वयम् अन्यतमकेन्द्रं चालयामः अस्माकं एतदेव वैशिष्ट्यमस्ति यत् प्रप्रथमतया एतेषु केन्द्रेषु विद्यमान 11 नाम 111 केन्द्रेषु प्रथमतया अस्माभिरेव संस्कृतमाध्यमेन प्रशिक्षणं दीयते इत्यतः एतद् अस्माकं विश्वविद्यालयस्य नाम दृष्ट्वा एव अस्मदीयाः संस्कृतज्ञाः सर्वे अत्र संस्कृतमाध्यमेन भविष्यति इति मत्वा ते झटिति एकस्मिन्नेव दिने सर्वे अपि अत्र रिजिस्ट्रेशन् कृतम् इति वयं महत् आनन्दम् अनुभवामः एवम् अग्रे कार्यक्रमस्य अस्य अग्रे सारणार्थम् अस्मिन्नेव क्रमे अस्माकं विश्वविद्यालयस्य कुलसचिवाः भवन्ति आचार्याः रमाश्री महोदयाः ताभ्यः तान् अहम् अनुरुन्धे ताः आगत्य किञ्चित् अस्मान् उद्बोधयन्तु इति Respected Vice Chancellor and the programmers, organizers, Professor Muralidhar Garu and Charukesh Garu and the staff the dear colleagues and my dear students. It is really a very pleasant morning to be with you in the occasion of inaugural session of Madan Malaviya Teacher Training Center. Actually, if you education system is always there from the past from many years in India, but with the British people, the education system has taken a complete shift from our cultural traditional education to the this thing, and English is given more importance, and also we have our role traditional sciences, but with the because of their organizational needs or business for their business purpose, they have trained Indians in certain areas like accounts, English language speaking, etc. There was a great shift in education after the British rule. Similarly, and in any education system, whatever be the timeline, there are three entities: students, teachers, and content. Students, teachers, and content. And these three things were never changed. But the only thing is, depending upon the content and depending upon the areas, or depending upon the teacher and students, the subjects are being taught. And the thing is, previously, students in our Indian education system after British rule, the thing is 10 plus 2 plus 3. Now there was a complete shift in the education system with the NEP 2020, National Educational Policy, which was implemented in 2020. And in previous, before NEP 2020, when the students were at the age of, when they completed 10th class, they have to choose the field in a broader way, either medical, engineering, commerce, accounts, or languages, or so. But after 2020, there was given a lot of freedom.
And the main objectives, the main five pillars of NEP 2020 is accessibility, accountability, affordability, equity, and quality. And affordability means even though students are very bright in education, in olden days they could not take the expensive courses like medicine and all. But that was that dividing line is now being erased. And did you ever hear the word digital divide? In in the British rule and afterwards, till late 90s, the quality of the standards of human being, whether they are noble, middle class, lower class, was determined by the income. But in the late 90s, the quality, the status of the human beings are measured by digital divide, how much they are easy with the technology. That was a slow shift after 80s in the after late 80s in India. So when, as I said earlier, there are three components. It's students, learners, and research. Research. So when students or learners are concerned, before NEP 2020, the electives are decided at the level of college. At the college education, they have to choose normal, apart from normal, except the professional courses, the other graduation UG courses like BA, BCom, BSc, like those things. There are some interdisciplinary, for example, physics, chemistry, maths, or physics, chemistry, biology. So there are collocative subjects. Collocation means the things which go hand in hand, like bread and butter, kudu, gudda, neeru, like even the elective groups also go in hand. But that is not so now. As told by Muralidhar, there are 8 areas are given importance. We'll talk about that later. And also distance is also distance difference is also maintained. Is not at all a problem now. Now students can study in one area, and the framework is designed in such a way that the student can pursue anywhere in India. Now regional is also not a problem. There are some, and there are two, broadly speaking, there are two entities, teachers and students. And for students, the one major head is there, Vikasita Bharat 2047. Actually, independent, by the year 2047, we will be completing 100th year of our independence. So, the Honorable Prime Minister thought that there should be a tremendous shift either in the education field, and based on that, the two areas, more importance is given to the students in Vikasit Bharat. Did you attend Bhasha Dinotshavam? And now multilingualism, more pedagogical things are added to this. And we should not stick to one language or one area. We have to have broad thinking about all the areas in India, and we are not belong to a certain area or certain language. That's why Yuva Bharat is Yuva tourism, because Bhasha Dinotshavam. And there are many the key areas, as said by Muralidhar. One is multilingualism, health, and economical fairness and economical improvement, and cultural heritage. So even mental health also is given higher priority. And if you remember, I think if I remember rightly, it's Vivekananda told that students' brains cannot be bags which can be filled up with words of different disciplines. That is not so. We have to inculcate thinking and implementing habits. And by the side, and in another building, IKS is being
going on. And more emphasis is given to Indian knowledge systems also. So what do you mean by, so the main objective of the students is to acquire knowledge. So there are three terms: intelligence, knowledge, and wisdom. So in wisdom is the facts and truths, the things that we have to learn. And wisdom is you on disseminating that knowledge, your abilities increase to apply whenever the situation comes. See, in our life, there may be many situations. We have to perform our role, students, teachers, job seekers, and as different roles as a family member. And whatever be the role, the wisdom comes into play. And intelligence is the right application of your wisdom into the correct situation. You have to correctly, rightly retrieve the information that you have already learnt. It's not only for, the education is not only for the job, even for your mental health, your mental status also. You have to keep peace and balanced mind. So in order to achieve that, in order to have a broad perspective about education and you are living in as an entity in the society, so these are all given more importance. And this platform is mainly meant for the teachers. So if you see, there are many components in the NEP 2020. You can choose one subject as core on which you give more focus, but there are many other things: ability enhancement courses, skill development courses, value based courses, research courses, whatever you studied and you have to apply in the labs, or apply in the, you can make the correct hypothesis and you can debate, and you cannot follow just by listening to the teachers. And if you see in normal classroom, whatever the teacher says, you will be listening to it without any arguments, without any debates. But that should not be so. You have to inculcate the habits of thinking, learning, and applying that into your day-to-day life. That so in a preparation is being done by the ministry, both for the teachers and for the students. And for the students, we have already known that that is Vikasit Bharat is the platform. For the teachers, this Mother Malaviya teaching training is the platform. In order to see, there should be a correlation between the learners and the teachers. In order to the compatibility between the teachers and learners, government is planning to prepare both the teachers and the students. And with this, I think I will put a stop to my speech, and I thank the organizers for giving me such a nice opportunity. Thank you, sir. धन्यवादः महोदय. एकस्मिन्नेव दिने एतादृश भव्यकार्यक्रमस्य आयोजने एवं च साङ्केतिकसहयोगदाने अपि महोदयाः दिने एकस्मिन्नेव बहु सहकारं कृतवत्याः. तासां सहयोगेन एव अद्य वयम् एतस्य कार्यक्रमस्य लैव् एवं फोटोग्राफी अपि वयं प्राप्तवन्तः इति पुनरेकवारं कार्यक्रमस्य पक्षतः महोदयाभ्यः धन्यवादान् वितनोमि. एवं यद्यपि अस्माकं विश्वविद्यालये विद्यमान अधिकारिणः बहुकालात् एतस्य केन्द्रस्य आनयनार्थं प्रयासं कृतवन्तः, सम्प्रति येषां प्रयत्नेन, येषां मार्गदर्शने च कार्यक्रमस्य अस्य एवं च केन्द्रस्य अस्य सुचारुरूपेण क्रियान्वयनं भवितुम् अर्हति इति तादृशाः महान्ताः अस्मदीयाः आचार्याः, नानाशास्त्रकृतभूरिपरिश्रमाः आचार्याः गुल्लपल्लि श्रीरामकृष्णमूर्तिमहोदयाः तानहम् अनुरुन्धे. भद्रायां समतौ यतेम इदमस्माकं तत्र आदर्शवाक्यं भवति भारतीयज्ञानपरम्परायाः. अस्माभिः बहुधा चिन्तनं कृतं, बहु कालात् प्रयासः क्रियते अत्र एकेडमिक् स्टाफ् कालेज् एकं भवतु इति. द्वित्राः पञ्चशः वा कुलपतयः तेषां कार्यकाले महान्तं प्रयत्नं कृतवन्तः. अत्र तस्मिन्नेव क्रमे अहमपि प्रयासं कृतवान्. तदर्थमेव नाम कार्यरतशिक्षकप्रशिक्षणकेन्द्रमिति स्थापितं, यस्य च संयोजको भवति अथवा डैरेक्टर् भवति अस्माकं पी वेङ्कटराव महोदयः. किन्तु एतच्च साक्षात् UGCतः ग्राण्ट् नागतं. तत्र कारणं किमिति विचारः कृतः. मदनमोहन मालवीय मिशन् कृते इतः पूर्वमपि अस्माकं क्रमशः चलति स्म. तद् एतद् रूपं
धरति इति मया न चिन्तितम्। अधुना किं जातं, मालवीया मिशन् टीचर् ट्रैनिङ्ग् सेण्टर् इति अस्य अचिरादेव, इत्युक्ते सेप्टेम्बर् मासे आरम्भः कृतः। तेनैव कारणेन तस्य च अस्माकम् अनुमतिः न दत्ता, एतदेव भवतु इति। अत्रान्तरे अस्मिन् विषये सर्वेपि तत्र नामाङ्कनं कृतवन्तः, तस्य कृते तत्र प्रयासं कृतवन्तः। पदे पदे अस्माकमेव परिचिताः भवन्ति, अस्माकं विश्वविद्यालये अव्याजप्रेमातिशयो भवति अधिकारिणः। ते च मां पदे पदे तत्र उक्तवन्तः, भवतां सकाशात् किमपि प्रपोजल् नागतमिति। तर्हि तदर्थम् अहमपि प्रयासं कृतवान्, इतरान् अपि प्रेरितवान्। अन्ततो गत्वा अस्माकं मुरलीधरराव् आगत्य तत्र अहं करोमि इति दीक्षां स्वीकृत्य सद्यः एव एतत् सर्वमपि अकौण्ट् इत्यादिकं सर्वमपि साधितवान्। यदा तु मया गतं तस्मिन् समये अस्य सञ्चालकः यो भवति तत् अस्माकं मित्रं भवति, उत्तरप्रदेशीयः, इटावाजनवासी। तदानीं भोः भवन्तः एवं कृतम्, एतावता नागतमिति। तदानीमेव एतदपि आगतं, गतसप्ताहे प्रगतसप्ताहे सद्यः एवम् आगतम् इति यदा चिन्तितम्, अधुना अहं प्रेषयामि 21 lakhs rupees एतस्य कृते क्रमशः आरम्भं कुर्वन्तु इति। मया चिन्तनं कृतम्, अधुना तु श्रान्ता वयं फ्याग् एण्ड् फैनान्शियल् इयर् भवति इति मया यदा चिन्तनं कृतं, तदानीम् एवं क्रियते चेत् एप्रिल्तः किमपि न लभ्यते, तर्हि मार्च् मासे एव अन्तिमसप्ताहे करणीयम् इति यदा चिन्तनं कृतं, तदानीं 20तः अद्य आरभ्य अयं कार्यक्रमः आरम्भणीयः इति। अस्य सम्पूर्णमेव भवतां ज्ञानमस्ति। प्रायः 26 पर्यन्तम् अस्माभिः 15 लक्ष अध्यापकानां प्रशिक्षणं देयम् एतन्माध्यमेन सम्पूर्णतया 111 नाम 111 तत्र सेण्टर् मध्ये भवेयुः इति अस्माभिः यावता प्रयासः कर्तुं शक्यते तावान् प्रयासः क्रियते एव। अहं चिन्तयामि एते सर्वेपि ये प्रविष्टाः तेषां पुनः प्रवेशो भवति न वा इति अन्या कथा। अस्मिन् विषये ये रिसर्च् पर्सन्स् भवन्ति, अस्माकं चन्द्रशेखरप्रभृतयः इतरेपि अनेके सन्ति, ते अत्र प्रवेशं बोधयितुं शक्नुवन्ति। प्रायः मासे 2 वारं भवति, 8 दिनानि भवन्ति, 16 दिनपर्यन्तम् अस्माकं तत्र प्रशिक्षणं भवति। तर्हि एतत् मध्याह्ने 2:30तः 5:00 इदं जायते। एवं रूपेण एकवारम् अस्माभिः रन् कृतं चेत् तत्रापि रिकार्डिङ्ग् भवति, सर्वमपि पश्यन्ति। वस्तुतः संस्कृतमाध्यमेन संस्कृतविश्वविद्यालयेषु अस्माकमेव प्रथमं स्थानम् अत्र दत्तमिति इतः पूर्वमपि तत्र कथितं वर्तते। संस्कृतमाध्यमेनैव इदं प्रशिक्षणं जायमानमस्ति इति एकः विषयः। इतोपि इतरभाषास्वपि यथा अधुना अस्माकं कुलसचिवः कथयति, इतरभाषाणामपि ज्ञानम् अपेक्षितं भवति, कदाचित् हिन्दीभाषायां कदाचित् आङ्ग्लभाषायामपि भवति चेत् इतरेपि नूतनाः आगच्छन्ति। तादृशाः रिसोर्स् पर्सन्स् अस्माकं विश्वविद्यालये एव अनेके सन्ति। एवं रूपेण अयं कार्यक्रमः चाल्यते। नाम अस्य कार्यक्रमस्य मध्याह्ने आरम्भः भवति, प्रायः सर्वेषामपि तत्र आन्लैन् तद्वारा लभ्यते एव। अद्य कदाचित् अस्य इत्युक्ते इदमेव नाम इन् सर्वीस् टीचर्स् ट्रैनिङ्ग् सेण्टर्, अनन्तरं च मालवीया मिशन् टीचर् ट्रैनिङ्ग् सेण्टर्, इदमेव पुनः किं भवति अस्माकम् एकेडमिक् स्टाफ् कालेज्। एतत् विषयत्रयेण इदं कार्यं कुर्यात्। त्रयः भिन्नाः भवन्ति। एकेडमिक् स्टाफ् कालेज् अपि भवेदिति मम सङ्कल्पः। एतदेव तद्रूपं धरति चेत् इतोपि महान् आनन्दः भवति। इतः पूर्वमपि अस्माकम् ओरियेण्टेशन् प्रोग्राम्स् तत् किं भवति, रिफ्रेशर् कोर्सेस् अस्माभिरेव चाल्यन्ते स्म। तदर्थमपि प्रयासः क्रियते।
तर्हि एतावता अयं शुभारम्भः अद्य एकादशी भवति, बुधवासरोपि भवति। अयं शुभारम्भः भवन्तः सर्वेपि समागताः अस्माकं चन्द्रशेखरमहोदयाः, तत्र बलचक्रवर्ती, एवमेव चन्दूलाल, एते सर्वेपि सन्ति। भवन्तः सर्वेपि अत्र समागत्य आरम्भं कृतवन्तः इति पुनरेकवारं विश्वविद्यालय अनुदान आयोगस्य अधिकारिणः, मन्त्रालय आयोगस्य अधिकारिणः कृते तेषां ते अभिनन्दनीयाः इति कथयित्वा, एवमेव गतपर्याये ये आगताः तैरपि अनेकाः सूचनाः दत्ताः। अस्माकं NEP विषये ये तत्र अस्माकं UGC सेक्रेटरी महोदयाः आगताः, ते अत्यन्तं सन्तुष्टाः NEP विषयेपि। एवमेव विकसितभारतविषये तस्यापि कार्यक्रमाः अवश्यं भवेयुः। अयमेकः विषयः। तृतीय ABC मध्ये तदपि अधुना चलति, भारतीयज्ञानपरम्परायां वर्क्शाप् चलति, तस्मिन्नपि विषये सन्तुष्टाः। अहम् अनुरोधं करोमि, एतेषां सर्वेषां कार्यक्रमाणां किमपि किं भवति तत् डिजिटलैजेशन् सम्यक्तया योजयामः चेत् अस्माकं तु अग्रे बहु उपयोगाय भवति। यत् सर्वमपि चलन्ति, प्रतिदिनं किमपि किमपि कुर्मः, तस्य तत्र रिजिस्टर्ड् इत्यादिकं कुत्रापि अस्माकं सेमुषी मध्येपि न आयाति, केवलम् इतः एव आयाति। एवं रूपेण न। गतदिने अहं च तत्र किं भवति, पब्लिक् लैब्ररीस् तस्य कृते किञ्चित् विकासाय कश्चन कार्यक्रमः कल्चरल् मिनिस्ट्रीतः आयोजितः। तत्र कार्यक्रमद्वयं भवति, इदमपि भवतां मनसि स्थापयन्तु। कार्यक्रमद्वयं नाम ये विश्वग्रन्थालयाः सन्ति तेषां पुष्टीकरणं। वयं च बाल्ये ग्रामात् आगताः, तेषां ग्रन्थालयानां कृते किञ्चित् पुष्टीकरणम् अपेक्षते चेत् कल्चरल् मिनिस्ट्रीतः, यथा भवतां ग्रामे, अस्माकं ग्रामे लघुग्रामः, तत्र नूतनः कश्चन ग्रन्थालयः स्थापयितुं शक्यते। यः ग्रन्थालयः वर्तते तस्य वृद्धिरपि वर्धनमपि कर्तुं शक्यते। तेन च अस्माकं जन्मदेशे विद्यमानानां सर्वेषाम् उपयोगाय भवति इति एका योजना। बहु धनमस्ति, न जानीमः। एतावत्पर्यन्तं न। अस्माकं यत् हौस् ट्याक्स् भवति किल, तत्र 2% तस्य कृते एव भवति, किन्तु एतद् धनं कुत्रापि केनापि नोपयुज्यते। अधुना केन्द्रसर्वकारेण तादृशा काचन योजना स्थापिता। तर्हि तदपि किं भवति, राजा राममोहन राय लैब्ररी फौण्डेशन् एका संस्था वर्तते। बहवः कालात् तस्यां संस्थायां बहुधनं वर्तते, केनापि न ज्ञायते। ये जानन्ति ते औत्तराः तत्रैव कार्यं कुर्वन्ति। दृष्ट्या दाक्षिणात्यः कश्चन नियुक्तः ह्यः सा मिलितः। स कथयति, सर्वप्रथमं दक्षिणेषु अयं कार्यक्रमः क्रियते। भवन्तोपि चिन्तयन्तु, वयं सर्वेपि ग्रामीणाः। ग्रामेषु अनेके तत्र ग्रन्थालयाः सन्ति। ग्रन्थालयानां विकासाय यदि सर्वकारतः यदि स्वीकुर्मः चेत् ते सर्वकारीयाः ददति, न वा ददति, ततः आगच्छति। तदपि केन माध्यमेन, अस्माकं ट्रेजरी भवति किल, ततः आगच्छति चेत् पुनः ते जनाः नैव यच्छन्ति। किञ्चित् जागरूका भवेम। यदि अस्माकं सामाजिक उत्तरदायित्वं ग्रन्थालयानां विकासः, तत्र डिजिटल् लैब्ररीस् इत्यादीनां स्थापना एवं भवति चेत् अस्माकं देशस्यापि विकासो जायते। अयमेकः प्रस्तावः तैः कृतः। अपरः प्रस्तावः विशेषतः अस्माकं कुलसचिवः महोदयमपि सूचयामि। तत्र किमस्ति, तदस्ति किल BHU मध्ये एतन्माध्यमेन 50 ग्रन्थालयाः तत्तत् प्रदेशेषु ते चाल्यन्ते। 50 इत्युक्ते तत्तत् प्रदेशेषु तद्धनं सर्वमपि सर्वकारात् आगच्छति। इतः एव अस्माभिः प्रेष्यते, तस्य सञ्चालनं भवति, नियुक्तयः भवन्ति। अस्माकं छात्राः अपि नियोजयितुं शक्यन्ते।
एतादृशी व्यवस्था अस्ति तस्य तादृशः उपक्रमः भवद्भिः करणीयः इति एकः उपायः तेन सूचितः। तर्हि वयम् अस्माकं किं भवति एकेडमिक् कौन्सिल् एजुकेटिव् कौन्सिल् मध्ये स्थापयित्वा अयं प्रस्तावः क्रियते चेत् 50 ग्रन्थालयाः अस्मदधीनाः भिन्नभिन्नप्रदेशेषु स्थापयितुं शक्यन्ते। अयं च केवलं बीजरूपेण ते सूचितवन्तः भवतां समक्षम् उपस्थापयामि। महान् सन्तोषः। शुभारम्भः अयम् आरम्भः अग्रे सर्वो भवतु। एकेडमिक् स्टाफ् कालेज् पर्यन्तम् इदं सेण्टर् अग्रे गच्छतु इति कथयित्वा विरमामि। धन्यवादाः महोदय। सम्प्रति आचार्यान् मुरलीधरराव महोदयेन अनुरुन्धे आगतानाम् अतिथीनां फलप्रदानेन सन्माननं कुर्वन्तु इति। सम्प्रति धन्यवादं समर्पणार्थम् अद्वैतवेदविभागे सहायकाचार्यरूपेण कार्यं कुर्वन्तः सन्ति अस्माकं डॉक्टर मनोज शिंदे महोदयाः। तान् अहं प्रार्थये ते आगत्य धन्यवादान् समर्पणं कुर्वन्तु। नमस्ते भाई। धन्यवाद समर्पणात् पूर्वं वस्तुतः इदं मालवीय मिशन टीचर ट्रेनिंग प्रोग्राम इति इदं केन्द्रं यदस्ति तद् विश्वविद्यालयस्य कृते प्राप्तम् इति महतः सौभाग्यस्य अयं हर्षस्य अयं विषयः। तदर्थम् आदौ अहम् अस्माकं कुलपतिवर्याः तेषां कृते अभिनन्दनं करोमि यत् तेषां कार्यवशादेव इदं केन्द्रम् अस्माभिः प्राप्तं वर्तते। तथा च ये च अस्य केन्द्रस्य संयोजकौ वर्तेते आचार्याः मुरलीधरराव महोदयाः तेषामपि अभिनन्दनम्। एवं च सहसंयोजकाः यः वर्तते डॉक्टर ए चारुकेशः महोदयः तेषां कृते अपि अभिनन्दनं विनिवेदयामि। तथा च वस्तुतः भारतदेशे बहवः विश्वविद्यालयाः वर्तन्ते। तेषु सर्वेषु अपि विश्वविद्यालयेषु केचन विश्वविद्यालयानां कृते एव इदं केन्द्रं प्राप्तमस्ति। तत्र प्राप्तेषु विश्वविद्यालयेषु अस्माकं विश्वविद्यालयः प्रथमः विश्वविद्यालयः एकः एव विश्वविद्यालयः अस्ति यः संस्कृतविश्वविद्यालयो वर्तते। तदर्थमपि अस्माकम् इदं सौभाग्यमेव इति अस्माभिः मन्तव्यम्। तथा च तस्य केन्द्रस्य अद्य उद्घाटनसमारोहः अत्र अस्माभिः आचरितः। उद्घाटनसमारोहे अस्माकम् अध्यक्षाः सन्ति अस्माकं कुलपतिवर्याः आचार्याः जी सर कृष्णमूर्तिमहाभागाः। तेषां कृते केन्द्रपक्षतः अहं धन्यवादान् वितनोमि। तथा च अस्माकं कुलसचिवाः आचार्याः रमाश्रीमहाभागाः ताभ्यः अपि केन्द्रपक्षतः धन्यवादान् वितनोमि। तथा च अस्य केन्द्रस्य ये सञ्चालकाः वर्तन्ते आचार्याः मुरलीधररावर्याः तेभ्यः अपि केन्द्रपक्षतः धन्यवादान् वितनोमि। यश्च अद्य कार्यक्रमस्य अस्य सञ्चालनं कृतवन्तः आचार्याः डॉक्टर चारुकेश महाभागाः सहसंयोजकाः केन्द्रस्य तेभ्यः अपि केन्द्रपक्षतः धन्यवादान् वितनोमि। तथा च येषां कृते इदं केन्द्रं चाल्यते ये अध्यापकाः अत्र समुपस्थिताः तेभ्यः अपि केन्द्रपक्षतः धन्यवादाः वितीर्यन्ते। तथा च ये मुख्याः एतादृशाः कार्यक्रमाः श्रोतव्याः। वस्तुतः अस्माकं ज्ञानपरम्परायाम् इदमुच्यते आचार्यात् पादमादत्ते। यस्तु कक्षायां यावद् वयं पठामः तत् अध्ययनस्य केवलं पादभागः भवति।
अन्यः यः अवशिष्टः भागः भवति तादृशं सर्वमपि ज्ञानम् एतादृशकार्यक्रम संयोजनेन कार्यक्रमस्य आयोजनानन्तरं तद् भागग्रहणेनैव अन्यद् अवशिष्टं ज्ञानम् अस्माभिः प्राप्तुं शक्यते। अतः इयं सर्वापि प्रक्रिया या वर्तते सा सर्वोपि विशेषतः छात्राणां कृते एव वर्तते। अतः तेभ्यः ये छात्राः अत्र उपस्थिताः तेभ्यः केन्द्रपक्षतः धन्यवादाः वितीयन्ते। धन्यवादाः। कार्यक्रमस्य सहसंयोजकाः शिन्दे महोदयः तेभ्यश्च धन्यवादान् वितनोमि। शान्तिमन्त्रेण कार्यक्रमस्य समापनं कुर्मः।